ॐ जग्नेन जगमयन्त देवास्तानि धर्माणि प्रथमान्याः देहमयिमागनागं सचन्त पूर्वे साध्याः शान्तिदेवाः हरि ओम् एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् हरि ओम् कात्यायनी च विद्महे कन्याकुमारी च धीमहि तन्नो देवी प्रचोदयात् हरि ओम् नारायणाय च विद्महे वासुदेवाय च धीमहि तन्नो विष्णु प्रचोदयात् हरि ओम् महालक्ष्मी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् हरि ओम् महागौरी च विद्महे शिवापत्नी च धीमहि तन्नो पार्वती प्रचोदयात् हरि ओम् तत्त्वपुरुषाय च विद्महे महादेवाय च धीमहि तन्नो रुद्र प्रचोदयात् हरि ओम् अंजनीनन्दनाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत प्रचोदयात् नानासुगन्धिपुष्पाणि यथा कालोद्भवानि च पुष्पाञ्जलिं मया दत्तां ग्रहण